अवदक्षिणाताहादे अवधोत्पाताहादे अवधराताहादे सर्वतो मां पाहि पाहि शमन्ताहादे। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्वत् तिष्ठति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो अनलो अनिलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वम् अग्निस्त्वं वायुस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः गणादीः पूर्वमुच्चार्य वर्णादीः सदनन्तरम् अनुस्वारपरतरः आभ्यन्तरसितं कालेन रुद्धम् एतत्तव मनुष्यरूपं गहार पूर्वरूपम् अगारो मध्यमरूपं नादस्सन्धानं सगंहिता सन्तिः सैषा गणेश विद्याः गणः रुचिः निच्छ्रुत् गायत्री छन्दः। हरिः ओम्। ॐ शां शुं सुब्रह्मण्याय नमः। ॐ नं सं सीं शरवण भव सत्यो जात हृदय ब्रह्म सृष्टिकारण सुब्रह्मण्य शिव। ॐ नित्य योगेशाय नमः स्वाहा। नमस्ते अस्तु भगवान् विश्वे।